संध्या भगवान की जय। श्री शनि स्तोत्रम श्री गणेशाय नमः। अस्य श्री शनैश्चरि स्तोत्रस्य दशत्रिषि श्री शनैश्चरो देवता त्रिष्टुप् छन्दः शनैश्चरे प्रीत्यर्थं जपे विनियोगः दशरथुवात् कौणोऽनन्त कौरोद्रोयमोऽथ बभ्रुः कृष्णासनि पिङ्गल मन्दसौरि नित्यं विस्मृतो यो हरते च पीडां तस्मै नमः श्रीरविरन्दनाय। सुरासुरः किं पुरुषोर्गेन्द्रः गन्धर्वविद्याधरपन्नङ्गाश्च पीड्यन्ति सर्वे विस्मस्तेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रः वन्याश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विस्मस्तेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि अत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विस्मस्तेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैमासगुणान्दान लोहेन नीलाम्बरदानतो वा क्रीडाति मन्त्रे निजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वतीपुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशास्तु सुगृहं प्रविष्ट अस्तदीयवारे सुनर सुखी स्यात् गृहाद् गतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। स्रष्टा स्वयंभू भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधारिग यजुः श्याममूर्तिः तस्मै नमः श्रीरविनन्दनाय। सन्न्याष्टकं यः प्रयतः प्रयाते नित्यं सुपुत्रः पशुबान्धवश्च पठेतु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थः पिङ्गलो बभ्रुः कृष्णो रौद्रोऽनन्दको यमः शौरिः शनैश्चरो मन्दः पिप्लादेन संसतुदः। एतानि दश नामानि प्रातरुत्थाय यः पठेत् शनैश्चरिकतां पीडान् कदाचित् भविष्यति। श्री शनैश्चरी स्तोत्र सम्पूर्णमूलि सन्ध्या भगवान् की जय।